केशवाय नमः। नारायणाय नमः। माधवाय नमः। ऋषिकेशाय नमः। गोविंदाय नमः। श्रीमद्भागवतं महापुराण श्रीमद्भागवत महापुराणस्य प्रथमः स्कन्धः अथ प्रथमोऽध्यायः। आज प्रथम और दूसरे अध्याय को शीघ्रता से पढ़ते हुए आगे पढ़ेंगे। अथ प्रथमोऽध्यायः। जन्माद्यस्य यतोऽन्व्यादितरश्चार्थेष्वभिज्ञः स्वराट् तेने ब्रह्म हृदय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारी मृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परम धीमहि धर्मः प्रोज्झेत कैतवोऽत्र प्रथमो निर्मत्सराणां यथा सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो यद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगम कल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गया लोकाय सहस्रसममासत त एकदा तु मुनेः प्रातुर्हर्तुहुताग्नयः सत्कृतं सूतमासीनां प्रक्षुरिदमादरात् ऋषयः ऊचुः त्वया खलु पुराणानि सेतिहासानि चानद आख्यातान्यप्यधीतानि धर्मशस्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूता परावरविदो विदुः वेत्थ त्वं सौम्य तत्सर्वं तत्त्वस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितं पुंसामेकान्तका श्रेयस्तन्नः संसेतुर्मर्हसि प्रायणाल्पायुषः सभ्य कलवस्मिन् भुगे युगे जनाः मन्दासु मन्दमतयो मन्दभाग्या ह्युपद्रुताः भूरिणि भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया ब्रूहि नः श्रद्धानानां येनात्मा सम्प्रसीदति श्रुत जानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानां हर्ष्य गानुवर्णितुं यस्यावतारभूतानां क्षेमाय च भवाय च आपन्नः संसृतिं घोरां यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यद्भि यद्विभेति स्वयं भयं यत्पादसंश्रयाः सूत मुनयः प्रशमायनाः सद्य पुनन्ति स्पृष्टाः स्वर्धुन्यापोऽनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेड्यकर्मणः शुद्धिकामो न शृणुयाद्यशः कलिमलापहम् तस्य कर्माणि दाराणि परिगीतानि सूरिभिः ब्रूहि नः श्रद्धानानां लीलया ददतः कला अथाख्याहि हरेर्धीमन्नवतार कथा शुभा लीला विदधतः स्वैरमैश्वर स्याद्मम मायया वयं तु तावित्रप्याम् उत्तमश्लोकविक्रमे यशृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः कलिमागतमज्ञाय कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सक्षणा हरेः त्वं न सन्दर्शितो धात्रा दुस्तरं निस्तितीर्षतां कलिं सत्त्वहरं पुंसां कर्णधार इवाणवं ब्रूहि योगेश्वर कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठामुधुनो पेते धर्मः कं शरणं गतः इति श्रीमद्भागवते महापुराणे
पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषियोपाख्याने प्रथमोऽध्यायः। अथ द्वितीय अध्यायः। तो अब दूसरे अध्याय को पढ़ते हैं। व्यास उवाच यदि सम्प्रश्न संहृष्टो विप्राणां रौमहर्षणि प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तं मनुपेतं पेतकृत्यं द्वैपायनो विरहकतारम् आजुहाव पुत्रेति तन्मयतया तर्वोऽभिनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि यः स्वानुभावमखिलश्रुतिसारं मे कमध्यायमदीपमतीतीर्षतां तमोऽन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां नारायणं नमस्कृत्यं नरं चैव नरोत्तरं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् जयमुदीरयेत् ततो जयमुदीरयेत् ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहं भवद्भिर्लोकमङ्गलं यत्कृता कृष्णसम्प्रश्नो येनात्मासु प्रसीदति स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहे तुक्य प्रतिहता ययात्मा सम्प्रसीदति वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं च यद हेतुकं धर्म स्वानुष्ठितः पुंसां विश्वक्सेन कथासु यः नोत्पादयद्यति रतिं श्रम एव हि केवलं धर्मस्य ह्यापवर्ग्यस्य नार्थोऽर्थो योपकल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः कामस्य नेन्द्रियप्रीतिर्लोभो जीवेत यावदा जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः वदन्ति तत्तत्त्वविदस्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवान्नीति शब्दयेत् तत्श्रद्धानां मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रम विभागशः स्वनुष्ठस्तस्य धर्मस्य संसिद्धिर्हरितस्तोषणं तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यकीर्तिव्यश्च ध्येयः पूज्यश्च नित्यदा यदनुध्यासिना युक्ताः कर्मग्रन्थि निबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिं शुश्रूषो श्रद्धधानस्य वासुदेव कथारुचिः स्यान्मत्स वेयो विप्राः पुण्यतीर्थेर्निषेवणात् शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तः स्थो ह्यं भद्राणि विधुनोति सुहृत्स्तां नष्टप्रायेष्वभद्रेषु नित्यं भागवतसेवया भगवत् भगवत्युक्तमश्लोके भक्तिर्भवति नैष्ठिकी तदा रजस्तमो भावाः कमलोभादयश्च ये चेत एतैर्नाविद्धं स्थितं सत्त्वे प्रसीदति एवं प्रसन्नमनसो भगवद्भक्तियोगितः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते भिद्यते हृदयग्रन्थे छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेव भगवती कुर्वन्त्यात्मप्रसादिनीं सत्त्वं रजस्त्वम् इति प्रकृतेर्गुणास्ते युक्तः परापुरुष एक इहास्य धत्ते स्थित्या दये हरिविरिञ्च हरेति संज्ञाः श्रेयांसि तत्र खलु सक्ततनोर्नृणां स्युः पार्थिवाद्यारुणो धूमस्तस्मादाग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद् ब्रह्मदर्शनं भेजिरे मुनयोत्थाग्रे भगवन्त मधोक्षजं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येनु तानिह मुमुक्षवो घोररूपानं हित्वा भूतपतिनाथ नारायण कला शान्ता भजन्ति यानु
सूयवः रजस्तमः प्रकृतय संशीला भजन्ति वै पितृभूतप्रजेशादीन् श्रियैश्वर्य प्रजेप्स्वः वासुदेव परा वेदा वासुदेव परा मखा वासुदेव परा योगा वासुदेव परा क्रियाः वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गतिः स एवदं ससर्जाग्रे भगवानात्ममायया सदसद्रदुपया चासौ गुणमय्या गुणो विभु तया विलस्यते स्वेषु गुणेषु गुणवानिव अन्तः प्रविष्ट आभाति विज्ञानेन विजृम्भितः यथा ह्यावहितो वह्निर्दारुष्वेकः स्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सक्त्वेन लोकान् वै लोकभावनः लीलावतारनुरतो देवतिर्यङ्गनरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषियोऽप्यख्याने द्वितीयोऽध्यायः। हरि ओम। तो हमने कल यहाँ तक जो है संस्कृत और हिंदी दोनों में ये अध्याय दो पहले पहले दो अध्याय पढ़े थे। आज जो है हम तीसरा अध्याय शुरू करेंगे। हरि ओम।